ॐ श्री गणेशाय नमः। अथ श्री आदित्यहृदयस्तोत्रम् विनियोगः। ॐ अस्य श्री आदित्यहृदयस्तोत्रमन्त्रस्य श्री अगस्त्यऋषिः अनुष्टुप् छन्दः। श्री आदित्यहृदयभूतो भगवान् ब्रह्मा देवता। ॐ बीजां रश्मिमतिरिति शक्तिः। ॐ तत्सवितुरित्यादि गायत्री कीलकां निरस्ता शेषविघ्नतया ब्रह्मविद्यासिद्धौ सर्वत्र जयसिद्धौ च विनियोगः। ततो युद्धपरिश्रान्तां समरे चिन्तया स्थितां रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितां दैवतैश्च समागम्य दृष्टुमभ्यागतो रणाम् उपगम्य ब्रवीद्रामगस्त्यो भगवास्तदा राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् नरीन् वत्सा समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनां जयावहं जपे नित्यमक्षयं परमं शिवां सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुवर्धनमुत्तमां रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतां पूज्यस्य विशस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेषा तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यमांपतिः पितरो वशवो साध्या यशिनो मरुतो मनुः वायुर्वह्नि प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यसविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डको शुभान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋक्यजुः सामपारगः धनवृष्टिरपामित्रो विन्दवीथिप्लवङ्गमः आतपी मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरयै पश्चिमाद्र्याद्रै नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहने विश्वकर्मणे नमस्तपो निघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतां तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः
एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाशकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमाप्तत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघवा ओजस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्त्वा तदागस्तु जगाम स यथा गताम् एतच्छ्रुत्वा महातेजा नष्टशोकाभवत्तदा धारयामासु प्रीतो राघवः प्रियात्मवान् आदित्यं प्रेक्ष्य बत्वा तु परं हर्षमवाप्नुवान् तिराच्यमशुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतो भवात् अथ रविरवत निरीक्ष्य रामं मुदितमना परमं प्रहस्यमाणः निशिचरपदि संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति ततो युद्धपरिश्रान्तां समरे चिन्तया स्थितां रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थितां दैवतैश्च समागम्य दृष्टुमभ्यागतो ऋणाम् उपगम्य ब्रवीद्रा मगस्त्यो भगवास्तदा राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् नरीन् वत्सा समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुवर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूज्यस्य विशस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेष तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यमांपतिः पितरो वशवो साध्या यशिनो मरुतो मनुः वायुर्वह्नि प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यसविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डको शुभान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋक्यजुः सामपारगः धनवृष्टिरपामित्रो विन्दवीथिप्लवङ्गमः आतपी मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमाद्र्याद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमग्राय वीराय सारंगाय नमो नमः
नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहने विश्वकर्मणे नमस्तपोनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतां तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाशकृतवश्यैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमाप्तत्सु पृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव ओजस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्त्वा तदागस्तु जगाम स यथा गताम् एतच्छ्रुत्वा महातेजा नष्टशोका भवत्तदा धारयामासु प्रीतु राघवः प्रियात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराच्यं शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविरवत निरीक्ष्य रामं मुदितमना परमं प्रहस्यमाणः निशिचरपदि संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति ततो युद्धपरिश्रान्तां समरे चिन्तया स्थिताम् रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थिताम् दैवतैश्च समागम्य दृष्टुमभ्यागतो रणम् उपगम्य ब्रवीद्रा मगस्त्यो भगवास्तदा राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् नरीन् वत्स समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुवर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूज्यस्य विशस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेष तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यमांपतिः पितरो वसवो साध्या यशिनो मरुतो मनुः वायुर्वह्नि प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यसविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डको शुभान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमोभेदी ऋक्यजुः सामपारगः धनवृष्टिरपामित्रो विन्दवीथि प्लवङ्गमः
आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरयै पश्चिमाद्र्याद्रै नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहने विश्वकर्मणे नमस्तपोनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वै भूतां तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गवस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाशकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमाप्तत्सु पृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव ओजस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्त्वा तदागस्तु जगाम स यथा गताम् एतच्छ्रुत्वा महातेजा नष्टशोकाभवत्तदा धारयामासु प्रीतो राघवः प्रियात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराच्यं शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविरवत निरीक्ष्य रामं मुदितमना परमं प्रहस्यमाणः निशिचरपदि संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति ततो युद्धपरिश्रान्तां समरे चिन्तया स्थितां रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितां दैवतैश्च समागम्य दृष्टुमभ्यागतो ऋणाम् उपगम्य ब्रवीद्रामगस्त्यो भगवास्तदा राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् नरीन् वत्सा समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुवर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूज्यस्य विशस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेष तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यमांपतिः पितरो वशवो साध्या यशिनो मरुतो मनुः
वायुर्वह्नि प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यसविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डको शुभान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋक्यजुः सामपारगः धनवृष्टिरपामित्रो विन्दवीथिप्लवङ्गमः आतपी मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरयै पश्चिमाद्र्याद्रै नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहने विश्वकर्मणे नमस्तपो निघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतां तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाशकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमाप्तत्सु कृच्छ्रेषु कान्तादेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघवा ओजस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्त्वा तदागस्तु जगां स यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोकाभवत्तदा धारयामासु प्रीतो राघवः प्रियात्मवान् आदित्यं प्रेक्ष्य बत्वा तु परं हर्षमवाप्नुवान् तिराच्यमशुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविरवद निरीक्ष्य रामं मुदितमना परमं प्रहस्यमाणः निशिचरपदि संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति ततो युद्धपरिश्रान्तां समरे चिन्तया स्थितां रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थितां दैवतैश्च समागम्य दृष्टुमभ्यागतो ऋणाम् उपगम्य ब्रवीद्रा मगस्त्यो भगवास्तदा राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्सा समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शिवम्
सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुवर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूज्यस्य विशस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेष तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यमांपतिः पितरो वसवो साध्या यशिनो मरुतो मनुः वायुर्वह्नि प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यसविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डको शुभान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋक्यजुः सामपारगः धनुवृष्टिरपामित्रो विन्दवीथिप्लवङ्गमः आतपी मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरयै पश्चिमाद्र्याद्रै नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहने विश्वकर्मणे नमस्तवो निघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतां तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाशकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमाप्तत्सु पृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव ओजस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्त्वा तदागस्तु जगाम स यथा गताम् एतच्छ्रुत्वा महातेजा नष्टशोकाभवत्तदा धारयामासु प्रीतो राघवः प्रियात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराच्यं शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविरवत निरीक्ष्य रामं मुदितमना परमं प्रहस्यमाणः निशिचरपदि संशयं विदित्वा
सुरगणमध्यगतो वचस्त्वरेति ततो युद्धपरिश्रान्तां समरे चिन्तया स्थितां रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितां दैवतैश्च समागम्य दृष्टुमभ्यागतो रणाम् उपगम्य ब्रवीद्रा मगस्त्यो भगवास्तदा राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् नरीन् वत्सा समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुवर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूज्यस्य विशस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेष तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यमांपतिः पितरो वशवो साध्या यशिनो मरुतो मनुः वायुर्वह्नि प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यसविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डको शुभान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋक्यजुः सामपारगः धनवृष्टिरपामित्रो विन्दवीथिप्लवङ्गमः आतपी मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरयै पश्चिमाद्र्याद्रै नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहने विश्वकर्मणे नमस्तपोनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वै भूतां तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाशकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमाप्तत्सु पृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघवा पूजस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो
रावणं त्वं जहिष्यसि। एवमुक्त्वा तदागस्तु जगाम स यथा गताम्। एतच्छ्रुत्वा महातेजा नष्टशोकाभवत्तदा। धारयामास सुप्रीतो राघवः प्रियात्मवान्। आदित्यं प्रेक्ष्य बत्वा तु परं हर्षमवाप्नुवान्। तिराच्यं शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधे तस्य धृतोऽभवत्। अथ रविरवत निरीक्ष्य रामं मुदितमना परमं प्रहस्यमाणः। निशिचरपदि संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। ततो युद्धपरिश्रान्तां समरे चिन्तया स्थितां। रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितां। दैवतैश्च समागम्य दृष्टुमभ्यागतो रणाम्। उपगम्या ब्रवीद्रा मगस्त्यो भगवास्तदा। राम राम महाबाहो शृणु गुह्यं सनातनम्। येन सर्वान् नरीन् वत्सा समरे विजयस्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम्। जयावहं जपे नित्यमक्षयं परमं शिवम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम्। चिन्ताशोकप्रशमनम् आयुवर्धनमुत्तमम्। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतम्। पूज्यस्य विशस्वन्तं भास्करं भुवनेश्वरम्। सर्वदेवात्मको हेष तेजस्वी रश्मिभावनः। एष देवासुरगणा लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः। महेन्द्रो धनदः कालो यमः सोमो ह्यमांपतिः। पितरो वशवो साध्या यशिनो मरुतो मनुः। वायुर्वह्नि प्रजाप्राणा ऋतुकर्ता प्रभाकरः। आदित्यसविता सूर्यः खगः पूषा गभस्तिमान्। सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान्। तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डको शुभान्। हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः। अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः। व्योमनाथस्तमो भेदी ऋक्यजुः सामपारगः। धनुवृष्टिरपामित्रो विन्दवीथिप्लवङ्गमः। आतपी मण्डले मृत्युः पिङ्गलः सर्वतापनः। कविर्विश्वो महातेजा रक्तः सर्वभूद्भवः। नक्षत्रग्रहताराणामधिपो विश्वभावनः। तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमाद्र्याद्रये नमः। ज्योतिर्गणानां पतये दीनाधिपतये नमः। जयाय जयभद्राय हरश्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे। भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने। कृतघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वहने विश्वकर्मणे। नमस्तपोनिघ्नाय रुचये लोकसाक्षिणे। नाशयत्तेष वैभूतां तदेव सृजति प्रभुः। पायत्तेष तपत्तेष
वर्षत्तेषगवस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाशकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमाप्तत्सु पृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव ओजस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्त्वा तदागस्तु जगाम स यथा गताम् एतच्छ्रुत्वा महातेजा नष्टशोकाभवत्तदा धारयामासु प्रीतो राघवः प्रियात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराच्यं शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविरवद निरीक्ष्य रामं मुदितमना परमं प्रहस्यमाणः निशिचरपदि संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति।